नमो भगवते वासुदेवाय। अथ श्री आदिनारायण स्तोत्रम्। ऋषया ऊचुः नमः परमकल्याणायात्मयोगिने जनार्दनाय देवाय श्रीधराय सुवेधसे। नमः परमकिञ्जल्क सुवर्णमुकुटाय च केशवायाति सूक्ष्माय ब्रह्मन्मूर्ते नमो नमः। नमः पङ्कजनाभाय हरये हरिवेधसे। नमो हिरण्यगर्भाय जगतः कारणात्मने। अच्युताय नमो नित्यम् उन्नताय नमो नमः। नमो मायापटच्छन्न जगद्धात्रे नमो नमः। संसारसागरोत्तार ज्ञानपोतप्रदायिने अकुण्ठमतये धात्रे सर्गस्थित्यन्तकारिणे। यथा हि वासुदेवेति प्रोक्तं पातकनाशनं तथा विलयमभ्येतु दैत्योऽयं मेघवाहनः। यथा न विष्णुभक्तेषु पापं नाप्नोति संस्थितं तथा विनाशमायातु दैत्योऽयं पापकर्मकृत्। स्मृतमात्रो यथा विष्णु सर्वं पापं व्यपोहति तथा प्रणाशमभ्येतु दैत्योऽयं मेघवाहनः। भवन्तु भद्राणि समस्तदोषाः प्रयान्तु नाशं जगतोऽखिलस्य। अभ्येत्य भक्त्या परमेश्वरस्य स्मृते जगद्धातरि वासुदेवे। यस्तं पूजयते भक्त्या एकादश्यान्नरोत्तमः सोऽश्वमेधफलं प्राप्य मोदते दिवि देवव्रत। गोलक्ष्यं ब्राह्मणे दत्त्वा यत् फलं प्राप्नुयान्नरः तदादिदेवं गोविन्दं दृष्ट्वा भक्त्या फलं लभेत्। कलौ कृतयुगस्तेषां क्लेशास्तेषां सुखाधिकाः। आदिनारायणो देवो येषां हृदयसंस्थितः। एकादश्यां रविदिने स्नात्वा सन्निहितो जले आदिनारायणं पूज्य मुच्यते भवबन्धनात्। इति श्रीस्कन्दपुराणे श्री आदिनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते वासुदेवाय। अथ श्री आदिनारायण स्तोत्रम्। ऋषया ऊचुः नमः परमकल्याणायात्मयोगिने जनार्दनाय देवाय श्रीधराय सुवेधसे। नमः परमकिञ्जल्क सुवर्णमुकुटाय च केशवायाति सूक्ष्माय ब्रह्मन्मूर्ते नमो नमः। नमः पङ्कजनाभाय हरये हरिवेधसे।
नमो हिरण्यगर्भाय जगतः कारणात्मने अच्युताय नमो नित्यम् उन्नताय नमो नमः नमो मायापटच्छन्न जगद्धात्रे नमो नमः संसारसागरोत्तार ज्ञानपोतप्रदायिने अकुण्ठमतये धात्रे सर्गस्थित्यन्तकारिणे यथा हि वासुदेवेति प्रोक्तं पातकनाशनं तथा विलयमभ्येतु दैत्योऽयं मेघवाहनः यथा न विष्णुभक्तेषु पापं नाप्नोति संस्थितं तथा विनाशमायातु दैत्योऽयं पापकर्मकृत् स्मृतमात्रो यथा विष्णु सर्वं पापं व्यपोहति तथा प्रणाशमभ्येतु दैत्योऽयं मेघवाहनः भवन्तु भद्राणि समस्तदोषाः प्रयान्तु नाशं जगतोऽखिलस्य अभ्येत्य भक्त्या परमेश्वरस्य स्मृते जगद्धातरि वासुदेवे यस्तं पूजयते भक्त्या एकादश्यान्नरोत्तमः सोऽश्वमेधफलं प्राप्य मोदते दिवि देवव्रत गोलक्ष्यं ब्राह्मणे दत्त्वा यत् फलं प्राप्नुयान्नरः तदादिदेवं गोविन्दं दृष्ट्वा भक्त्या फलं लभेत् कलौ कृतयुगस्तेषां क्लेशास्तेषां सुखाधिकाः आदिनारायणो देवो येषां हृदयसंस्थितः एकादश्यां रविदिने स्नात्वा सन्निहितो जले आदिनारायणं पूज्य मुच्यते भवबन्धनात् इति श्रीस्कन्दपुराणे श्री आदिनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते वासुदेवाय। अथ श्री आदिनारायण स्तोत्रम्। ऋषय ऊचुः नमः परमकल्याण कल्याणायात्मयोगिने जनार्दनाय देवाय श्रीधराय सुवेधसे नमः परमकिञ्जल्क सुवर्णमुकुटाय च केशवायाति सूक्ष्माय ब्रह्मन्मूर्ते नमो नमः। नमः पंकजनाभाय हरये हरिवेधसे नमो हिरण्यगर्भाय जगतः कारणात्मने अच्युताय नमो नित्यम् उन्नताय नमो नमः। नमो मायापटच्छन्न जगद्धात्रे नमो नमः। संसारसागरोत्तार ज्ञानपोतप्रदायिने अकुण्ठमतये धात्रे सर्गस्थित्यन्तकारिणे यथा हि वासुदेवेति प्रोक्तं पातकनाशनं तथा विलयमभ्येतु
दैत्योऽयं मेघवाहनः यथा न विष्णुभक्तेषु पापं नाप्नोति संस्थितं तथा विनाशमायातु दैत्योऽयं पापकर्मकृत् स्मृतमात्रो यथा विष्णु सर्वं पापं व्यपोहति तथा प्रणाशमभ्येतु दैत्योऽयं मेघवाहनः भवन्तु भद्राणि समस्तदोषाः प्रयान्तु नाशं जगतोऽखिलस्य अभ्येत्य भक्त्या परमेश्वरस्य स्मृते जगद्धातरि वासुदेवे यस्तं पूजयते भक्त्या एकादश्यान्नरोत्तमः सोऽश्वमेधफलं प्राप्य मोदते दिवि देवव्रत गोलक्ष्यं ब्राह्मणे दत्त्वा यत् फलं प्राप्नुयान्नरः तदादिदेवं गोविन्दं दृष्ट्वा भक्त्या फलं लभेत् कलौ कृतयुगस्तेषां क्लेशास्तेषां सुखाधिकाः आदिनारायणो देवो येषां हृदयसंस्थितः एकादश्यां रविदिने स्नात्वा सन्निहितो जले आदिनारायणं पूज्य मुच्यते भवबन्धनात् इति श्रीस्कन्दपुराणे श्री आदिनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते वासुदेवाय। अथ श्री आदिनारायण स्तोत्रम्। ऋषय ऊचुः नमः परमकल्याण कल्याणायात्मयोगिने जनार्दनाय देवाय श्रीधराय सुवेधसे नमः परमकिञ्जल्क सुवर्णमुकुटाय च केशवायाति सूक्ष्माय ब्रह्मन्मूर्ते नमो नमः। नमः पंकजनाभाय हरये हरिवेधसे नमो हिरण्यगर्भाय जगतः कारणात्मने अच्युताय नमो नित्यम् उन्नताय नमो नमः। नमो मायापटच्छन्न जगद्धात्रे नमो नमः। संसारसागरोत्तार ज्ञानपोतप्रदायिने अकुण्ठमतये धात्रे सर्गस्थित्यन्तकारिणे यथा हि वासुदेवेति प्रोक्तं पातकनाशनं तथा विलयमभ्येतु दैत्योऽयं मेघवाहनः यथा न विष्णुभक्तेषु पापं नाप्नोति संस्थितं तथा विनाशमायातु दैत्योऽयं पापकर्मकृत् स्मृतमात्रो यथा विष्णु सर्वं पापं व्यपोहति तथा प्रणाशमभ्येतु दैत्योऽयं मेघवाहनः भवन्तु भद्राणि समस्तदोषाः प्रयान्तु नाशं जगतोऽखिलस्य
अभ्येत्य भक्त्या परमेश्वरस्य स्मृते जगद्धातरि वासुदेवे यस्तं पूजयते भक्त्या एकादश्यां नरोत्तमः सोऽश्वमेधफलं प्राप्य मोदते दिवि देवव्रत गोलक्ष्यं ब्राह्मणे दत्त्वा यत् फलं प्राप्नुयान्नरः तदादिदेवं गोविन्दं दृष्ट्वा भक्त्या फलं लभेत् कलौ कृतयुगस्तेषां क्लेशास्तेषां सुखाधिकाः आदिनारायणो देवो येषां हृदयसंस्थितः एकादश्यां रविदिने स्नात्वा सन्निहितो जले आदिनारायणं पूज्य मुच्यते भवबन्धनात् इति श्रीस्कन्दपुराणे श्री आदिनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय नमः।